येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अण्सप्ज्ञायाम् इति वार्तिकपर्यन्तं वयं ह्यः दृष्टवन्तः। इदानीं तदेव चतुर्षु मासेषु भवन्ति इति चातुर्मास्यानि यज्ञकर्माणि अण्सप्ज्ञायां चातुर्मासी पौर्णमसि अण्णं दत्वा द्वीप तस्य च दक्षिणा यज्ञाख्येभ्यः इति अग्रिमं सूत्रम्। तस्य च दक्षिणा यज्ञाख्येभ्यः इति चतुष्पदं सूत्रम्। तस्य दक्षिणा इत्यर्थे अत्र सूत्रार्थः दत्तः अस्ति। यज्ञकालनिवृत्तिभ्यः ठञ् इत्यर्थः। तस्य दक्षिणा इत्यर्थे यज्ञकालवृत्तिभ्यः ठञ् स्यात् इत्यर्थः। यज्ञकालवृत्तिभ्यः इति उक्तम्। अर्थात् यज्ञकालं यज्ञाख्येभ्यः अर्थात् यज्ञकालं यद्वदति तादृश यज्ञकालसम्बन्धी षष्ठी समर्थ तस्य यज्ञस्य आख्यानं यज्ञस्य आख्यानं यत् करोति अर्थात् यज्ञकालं सूचयति इत्यर्थे यज्ञकालं सूचयति इत्यर्थे तादृश यज्ञकालसम्बन्धी यज्ञाख्येभ्यः प्रातिपदिकेभ्यः किं भवति दक्षिणा अर्थे ठञ् स्यात् इत्यर्थः। दक्षिणा इत्यर्थे ठञ् प्रत्ययः स्यात्। द्वादशाहस्य दक्षिणा द्वादशाहिकी इति उदाहरणम्। द्वादशाहस्य दक्षिणा द्वादशाहिकी इति। तत्र द्वादशाहस्य दक्षिणा इति विग्रहवाक्यम्। अर्थात् 12 दिनेषु संवत्स्यमानः यज्ञः तस्य दक्षिणा इत्यर्थः। 12 अहस्सु संवत्स्यमानस्य यज्ञस्य दक्षिणा इत्यर्थे द्वादशाहिकी इति शब्दः। द्वादशाः शब्दात् ठञ् प्रत्यये इक आदेशे द्वादशाहिकी इति रूपं भवति। तत्र आख्या इति शब्दस्य प्रयोगेण आख्याग्रहणात् आख्या इति शब्दस्य प्रयोगेण किं भवति तत्र एतदुक्तम् आख्या इत्यस्य प्रयोगेण कालवृत्तिम् अतिरिच्यापि अकालादपि इति उक्तम्। कालवृत्तिम् अतिरिच्य यज्ञबोधक शब्देभ्यः अपि ठञ् प्रत्ययः भवति। केवलं कालवृत्ति इति नास्ति।
अकालादपि इति उक्तम्। आख्याग्रहणात् अकालादपि एवं भवति इत्यर्थः, प्रत्ययाः भवन्ति इत्यर्थः। उदाहरणाय तत्र अग्निष्टोमिकी वाचपेयिकी इति उदाहरणद्वयं दत्तम्। द्वादशाः इति केवलं कालवाचकशब्दः नास्ति, अत्र अग्निष्टोमस्य दक्षिणा इत्यर्थे अग्निष्टोमिकी इति प्रयोगः। अनन्तरं तत्र किमस्ति, वाचपेयिकी इति, वाचपेयस्य दक्षिणा इति वाचपेयिकी, वाचपेययागः, वाचपेययज्ञस्य दक्षिणा एवं शब्दः भवति। अस्तु, तर्हि तावदेव तत्र वक्तव्यमस्ति। तत्र तस्मिन् प्रकरणे अन्तिमं सूत्रं तत्र च दीयते कार्यं भववत् इति अग्रिमं सूत्रम्। तत्र च दीयते कार्यं भववत् इति कालात् इति तत्र अनुवर्तते। अतिदेशसूत्रमस्ति भववत्। भववत् इत्युक्ते यदा सप्तमी समर्थ कालवाचि तत्र दीयते तत्र कार्यम् इत्यर्थयोः सप्तम्यन्तात् कालवाचिनः तत्र भवः इव उक्तं खलु, तत्र भवः, तादृश भववत् प्रत्ययाः भवन्ति इत्यर्थः। तत्र भवः इति सूत्रेण यद् भवार्थे ये प्रत्ययाः विहिताः तादृश प्रत्ययाः अत्रापि भवन्ति इत्यर्थः। तत्र दीयते तत्र कार्यम् इत्यर्थयोः सप्तम्यन्तात् कालवाचिनः भववत् प्रत्ययाः स्युः इति सूत्रार्थः। तत्र दीयते तत्र कार्यम् इत्यर्थे। यदा प्रावृषि दीयते कार्यं, प्रावृषि दीयते इति वा प्रावृषि कार्यं वा इत्यर्थे प्रावृषेण्यम् इति उदाहरणम् पूर्वमपि आगतमस्ति। वर्षा ऋतु, तत्र वर्षा ऋतु मध्ये यद् ददाति तत्, अन्यथा तस्मिन् काले यत् करणीयं तत् इत्यर्थे प्रावृषेण्यः इति सूत्रं स्मरतु। तत्र भवः इत्यर्थे प्रावृष शब्दात् तत्र एण्यः इति प्रत्ययः आगतः, ते स प्रत्ययः अत्रापि भवति। प्रावृषेण्यः इति भवार्थे विहितः इहापि भवति इत्यर्थः। पश्यतु, प्रावृषेण्यः इति भवार्थे विहितः प्रत्ययः किं भवति, अत्रापि भवति, भववत् भवति। तेन किं भवति, प्रावृषि दीयते कार्यं वा इत्यर्थे प्रावृषेण्यम् इति रूपं भवति। शारदं शरदि दीयते कार्यं वा इत्यर्थे सन्धिवेलाद् नक्षत्रेभ्यो अण् इति सूत्रम् अस्माभिः पठितं पूर्वं चतुर्थाध्यायस्य तृतीयपादे। सन्धिवेलाद् नक्षत्रेभ्यो अण् इति सूत्रेण ऋतु अस्ति खलु, शरद ऋतु अस्ति, तत्र तेन सूत्रेण तत्र अण् प्रत्ययः भवति। अण् प्रत्ययो भूत्वा तत्र शारदम् इति रूपं भवति। शारदम् इति रूपम्। तावदेव तत्र वक्तव्यमस्ति। एतेन सूत्रेण सह भाष्यकारस्य सहमति नास्ति।
भाष्यकारः एतं सूत्रं पूर्वसूत्रस्य पूरकम् इत्येव चिन्तयति। तत्र मनोरमायां दत्तमस्ति वस्तुतस्तु तत्र कार्यं दीयते इत्यर्थे यज्ञाख्येभ्यः भगवत्प्रत्ययाः स्युः इत्यर्थः इति भाष्यं। तदपि पश्यतु, इदं वृत्त्यनुरोधेन वृत्त्यनुसारम् एवम् उक्तं, परन्तु वस्तुतः तु तत्र कार्यं दीयते इत्यर्थे यज्ञाख्येभ्यः भगवत्प्रत्ययाः स्युः इति। अग्निष्टोमे दीयते भक्तम् इति अग्निष्टोमिकम्, कार्यग्रहणात् अग्निष्टोमे दीयते हिरण्यम् इति अत्र न भवति। हिरण्यविषयः अत्र न भवति, न हि अग्निष्टोमे हिरण्यां क्रियते इति भाष्यते। तर्हि अयं विषयः पूर्वसूत्रस्य पूरकविषयः अस्ति इति भाष्यकारस्य मतं, परन्तु भट्टोजीदीक्षितः एतस्य स्वतन्त्ररूपेण विवरणं कृतवान् एतस्य सूत्रस्य इति। एवं तत्र पक्षद्वयम् अस्ति। इति अत्र अयं विषयः अत्र सम्पन्नः। विषयः सम्पन्नः नास्ति, केवलमेकं प्रकरणं तत्र अग्रे गच्छति। अथ ठञ् विधि प्रकरणम्। ठञ् एव विषयः अग्रे अनुवर्तते। अनन्तरं तत्र तस्य अपवादप्रत्ययाः अपि भवन्ति। व्युष्टादिभ्यो अण्ण, व्युष्टादिभ्यो अण्ण इति अग्रिमं सूत्रम्। व्युष्टादिगणः, व्युष्टादिगणः, व्युष्टादिगणे पठितशब्दाः व्युष्ट, नित्य, निष्क्रमण, प्रवेशन, उपसंक्रमण, तीर्थ, आस्तरण, संग्राम इत्यादि संघात इति व्युष्टादिगण पठितशब्दाः। तेभ्यः शब्देभ्यः व्युष्टशब्दस्य प्रभातकालः इत्यर्थः, व्युष्टशब्दस्य प्रातःकालः इत्यर्थः। तर्हि तत्र व्युष्टादिगणपठितशब्देभ्यः किं भवति? तत्र च दीयते इत्यर्थे तत्र च दीयते कार्यम् इति अनुवर्तते। अत्र तत्र दीयते कार्यम् इति अत्र अनुवर्तते। तदनन्तरं तत्र च दीयते कार्यम् इति अनुवर्तते। दीयते कार्यं वा इत्यर्थे सप्तम्यन्तेभ्यः व्युष्टादिभ्यः अण् स्यात् इति सूत्रार्थः। सूत्रार्थः मनोरमायाम् अस्ति। तत्र च दीयते कार्यम् इति अनुवर्तते। दीयते कार्यं वा इत्यर्थे सप्तम्यन्तेभ्यः व्युष्टादिभ्यः अण् स्यात्। ठञः अपवादः। ठञः अपवादः। किं भवति तत्र? एकनिमेषः। किं रूपं भवति तत्र? व्युष्टे दीयते, व्युष्टे दीयते, व्युष्टं प्रभातम् इति उक्तं, मनोरमायाम् अस्ति। व्युष्टं प्रभातम्। व्युष्टे दीयते अथवा व्युष्टे कार्यम् इत्यर्थे व्युष्ट, तीर्थ, संग्राम, प्रवास इत्यादि तत्र अग्रे अस्ति। व्युष्टे दीयते कार्यं वा इति वैयुष्ट्यं, वैयुष्टम् इति रूपं। वैयुष्टं भवन्तः जानन्ति,
वैयुष्टम् इत्यत्र तत्र ऐ च आगमः भवति तद् वयं जानीमः यदा वैयाकरणः इव व्युष्ट अण्ण ऐ च आगमः भवति तरः व ऐ उष्ट अ न युवाभ्यां पदान्ताभ्याम् इति सूत्रं स्मरतु तत्र न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इति सूत्रं वयं पूर्वं पठितवन्तः तेन ऐच् आगमः भवति किं रूपं भवति वैयुष्टम् इति रूपं भवति वैयुष्टम् वैयुष्टम् इति रूपं भवति एवमेव अन्य उदाहरणानि तीर्थशब्दः अस्ति तत्र सङ्ग्रामशब्दः अस्ति सङ्ग्रामे दीयते इति तत्र साङ्ग्राम इति एवं शब्दाः अग्निपदादिभ्यः उपसंख्यानम् इति वार्तिकम् अग्निपदादिभ्यः उपसंख्यानम् तत्र अग्निपदादि तत्र गणः अग्निपदादिभ्यः उपसंख्यानम् इत्यत्र अग्निपद पीलुमूल प्रवास उपवास इत्यादि आकृतिगणः एते शब्दाः इति अग्निपदादिगणः तत्र आगतेभ्यः शब्देभ्यः अपि एवमेवं तत्र दीयते कार्यम् इत्यर्थे अण् प्रत्ययः भवति अण् प्रत्ययः भवति तत्र अग्निपदे दीयते इति अग्निपदे दीयते कार्यं वा इति आग्निपदम् इति उदाहरणम् अग्निपदं नाम तत्र उषरप्रदेशः यत्र उषरभूमिः भवति यत्र कृषिकार्यादिकं न भवति तादृशप्रदेशः अग्निपदम् इत्युच्यते अग्निपदे दीयते अग्निपदे कार्यम् इत्यर्थे आग्निपद इति शब्दः आग्निपद इति शब्दः अग्निपदम् एवमेवं पैलुमूलम् इति शब्दः पीलु इति वृक्षविशेषः पीलु पाहीकदेशे एते वृक्षाः बहवः भवन्ति स्म पीलुवृक्षाणां वनानि भवन्ति स्म तत्र चौर्यादिकं तत्र भवति स्म इति वदति पीलुवनं भवति स्म तत्र तर्हि पीलुवृक्षस्य तत्र पीलुमूले दीयते कार्यं पीलुमूले दीयते अथवा कार्यम् इत्यर्थे अण्प्रत्यये पैलुमूलम् इति शब्दः भवति पैलुमूलम् इति शब्दः तेन यथा कथा च हस्ताभ्यां नयतौ इति सूत्रम् तेन यथा कथा च हस्ताभ्यां नयतौ यथा कथा च इति एक अव्ययमस्ति यथा कथा च इति अव्ययसङ्घातः अस्ति सः यथा कथा च इति एक अव्ययसङ्घातः अस्ति तत्र तस्य आशयः यथा कथा इति किमपि न
अनादरेण यद्दीयते इत्यर्थे यथा कथा च इति शब्दः। यथा कथा च इति अनादरं दर्शयति। याथा कथाचम् इत्युक्ते यत्किमपि वस्तुविशेषम् अनादरेण ददाति तर्हि तस्य कृते शब्दः अस्ति याथा कथाचम् इति शब्दः। यथा कथापि ददाति इत्यर्थः। यथा कथा च इति शब्दात् याथा कथाचम् इति शब्दः निष्पद्यते। एषः अपि कश्चन नवीनः शब्दः। तत्र एवमस्ति, प्रकृत्योः प्रत्ययोश्च यथासङ्ख्यं तत्र किं किं भवति इति पश्यामः। दीयते कार्यात् इति अनुवर्तते। तत्र यथा कथा च इत्यव्यायसङ्घातात् तृतीयान्तात् हस्तशब्दात् च यथासङ्ख्यं नयतौ स्तः। यथा कथा च शब्दात् न प्रत्ययः, हस्तशब्दात् यत् प्रत्ययः। एवं यथासङ्ख्यं तत्र नियमः। सूत्रार्थः स्पष्टः। यथा कथ च इति अव्ययसङ्घातात् तृतीयान्तात् हस्तशब्दात् च यथासङ्ख्यं न यतौ न प्रत्ययः यत् प्रत्ययः। तत्र शब्दाभ्यां यथासङ्ख्यमस्ति, अर्थाभ्यां तु यथासङ्ख्यं नैष्यते इति तत्र एकं विवरणम्। तत्र किमुक्तम्? अर्थाभ्यां तु यथासङ्ख्यं नैष्यते। तत्र किमस्ति? सः वदति यथासङ्ख्यनियमः अत्र स्वीकृतः अस्ति। यथासङ्ख्यं भवति चेत् यथा कथ च शब्दात् न प्रत्ययः, हस्तशब्दात् यत् प्रत्ययः च। एषः किं वक्तुमिच्छति इति न जानामि। अस्तु, अर्थाभ्यां प्रकृत्योः प्रत्ययोश्च यथासङ्ख्यं न तु दीयते कार्यम् इत्यनयोः इत्यर्थः। अस्तु, अर्थाभ्यां तु यथासङ्ख्यं नास्ति इत्यर्थः। अर्थात् तत्र अर्थद्वयमस्ति, न दीयते तथा किमस्ति कार्यम् इति अर्थद्वयमस्ति। तर्हि प्रथमशब्दात् दीयते इति, द्वितीयशब्दात् कार्यम् इति तथा यथासङ्ख्यत्वं नास्ति इत्यर्थः। तथा यथासङ्ख्यत्वं नास्ति। उभयोरपि उभाभ्यामपि पदाभ्यां दीयते इत्यपि कार्यमित्यपि अर्थः भवति। तत्र कारणं तत्र प्रत्ययौ द्वौ, प्रत्ययस्य अर्थौ अपि द्वौ। तर्हि प्रथमशब्दात् प्रथमार्थः, द्वितीयशब्दात् द्वितीयार्थः इति नास्ति इति तस्य अर्थाभ्यां तु यथासङ्ख्यं न इष्यते। अर्थाभ्यां तु किं भवति? अर्थाभ्यां तु उभयमपि भवति। अर्थात् तेन कारणेन तत्र पश्यतु, यथा कथा च दीयते कार्यं वा याथा कथाचम् इति उभय अर्थद्वयमपि अस्ति तत्र। अन्यथा याथा कथ च शब्दात् दीयते इत्यर्थे, अनन्तरं हस्तशब्दात् कार्यम् इत्यर्थे एवं भवति स्म यथासङ्ख्यं। तथा नास्ति। तद् दर्शयितुमेव आचार्यः तथा वाक्यमेकम् उक्तवान्। यथा कथ च शब्दः, यथा कथ च शब्दात् कः प्रत्ययः?
न प्रत्ययः आदिवृद्धि याथा कथा च आ यस्यति चेत् यकारलोपः याथा कथा च आयाथा कथा च सुप्रत्ययमादेशे याथा कथा च अनादरेण देयं कार्यं वा इत्यर्थः अनादरेण देयम् अथवा अनादरेण कार्यम् इति उभयार्थे एतत् भवति हस्तेन दीयते अथवा हस्तेन कार्यम् इत्यर्थे हस्त्यम् इति प्रयोगः हस्त्यम् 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 इति प्रयोगः भवति पुनः अग्रे अग्रिमं सूत्रं किमस्ति सम्पादिनि सम्पादिनि तेन इत्येव इत्युक्ते तेन इत्यनुवर्तते ठञ् प्रत्ययः सम्पादिनि इति एकपदं सूत्रम् तृतीया समर्थ प्रातिपदिकात् सम्पादिनि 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 इत्यर्थे तत्र अलङ्काररूपेण कृतमिति शोभनं कृतमित्यर्थे सम्पादः नाम सम्पत्तिः शोभा अस्य अस्ति इति सम्पादी तस्मिन् इत्यर्थे तृतीयान्तात् ठक् इत्यर्थः तत्र शास्त्रशब्दः एवमस्ति सम्पादि इति शब्दः सम्पादि तस्य सप्तमी सम्पादिनि सम्पादः सम्पत्तिः शोभा तर्हि सम्पादिनि इत्युक्ते शोभितम् इत्यर्थः कर्णवेष्टकाभ्यां सम्पादि मुखं कर्णवेष्टकाभ्यां सम्पादि मुखम् इत्युक्ते कर्णवेष्टकिकं मुखं कर्णालङ्काराभ्याम् अवश्यं शोभते इत्यर्थः पश्यतु कर्णवेष्टकाभ्यां कर्णवेष्टकं नाम कर्णभूषणं कर्णे यत् स्थापयति महिलाः यदा इदानीं पुरुषाः अपि धरन्ति कर्णभूषणं तर्हि कर्णभूषणम् इति कर्णवेष्टकमिति शब्दः तर्हि कर्णवेष्टकाभ्यां सम्पादि शोभितम् इत्यर्थः सम्पादि मुखम् इत्यर्थे कर्णवेष्टक शब्दात् ठञ् प्रत्ययः भवति कर्णवेष्टक ठञ् इक आदेशः आदिवृद्धि कार्णवेष्टकिक सुप्रत्ययेन पुस्कलिङ्गे कार्णवेष्टकिकम् मुखम् इत्यर्थः कर्णालङ्काराभ्याम् अवश्यं शोभते इत्यर्थः अग्रिमं सूत्रं कर्मवेशाद्यत् कर्मणा सम्पादि कर्मण्यं शौर्यं कर्मणा शोभते इति कर्मवेशाद् सम्पादिनि इति अनुवर्तते तृतीयान्तात् कर्मशब्दात् वेशशब्दात् च सम्पादिन्यर्थे यत् स्यात् इत्यर्थः मनोरमायामस्ति तृतीयान्तात् कर्मन् शब्दात् वेशशब्दात् च सम्पादिन्यर्थे यत् स्यात्
यत् स्यात् इत्यर्थः। यत् स्यात् इत्यर्थः। तर्हि कथं भवति तत्र कर्मणा सम्पादि कर्मण्यं शौर्यं, कर्मणा सम्पादि कर्मण्यं शौर्यं, कर्मणा यत् शौर्यं ज्ञायते यस्य कस्यापि, कर्मणा यस्य कस्यापि यदा शौर्यं जायते स कर्मण्यं शौर्यं। तर्हि कर्मन् शब्दः, कर्मन् शब्दात् यत् प्रत्ययः कर्मन् या कर्मण्य नकारस्य नत्वे कर्मण्य इति शब्दः। कर्मण्यम् इति, कर्मण्यं नाम कर्मण्यम् इति कस्य विशेषणं? शौर्यम् इत्यस्य विशेषणमत्र कर्मण्यं शौर्यम्। कर्मणा कस्यचित् शूरत्वं ज्ञायते तर्हि कर्मण्यं शौर्यम्। वेषेण सम्पादि वेश्यः नटः। वेषः नाम कृत्रिमः आकारः, वेशभूषा। नटः, नाटकेषु तत्र नटः वेशभूषादिकं करोति खलु, तर्हि सः वेषेण शोभते, वेषेण सम्पादि इति वेश्यः इति शब्दः। वेश्यः, वेश्यः नटः, वेषशब्दात् यत् प्रत्ययः वेश्यः नटः। वेषः नाम कृत्रिमः आकारः इत्यर्थः। वेषः नाम कृत्रिमः आकारः। तस्मै प्रभवति संतापादिभ्यः इति अग्रिमं सूत्रम्। तस्मै प्रभवति संतापादिभ्यः, चतुर्थ्यन्तेभ्यः संतापादिभ्यः प्रभवति इत्यर्थे ठञ् प्रत्ययः स्यात् इति सूत्रार्थः। संतापादिगणः, संतापादिगणपठितशब्देभ्यः इत्यर्थः। तत्र संताप, सन्नाह, संग्राम, संयोग, संपराय, संवेशन, संवेश इति बहवः शब्दाः तत्र सन्ति। उपवासः, प्रवासः, संघातः इत्यादि शब्दाः भवन्ति। तर्हि संतापाय प्रभवति सांतापिकः इति उदाहरणम्। सूत्रार्थः चतुर्थ्यन्तेभ्यः, चतुर्थ्यन्तेभ्यः संतापादिभ्यः प्रभवति इत्यर्थे, प्रभवति इत्यर्थे ठञ् प्रत्ययः स्यात्। सूत्रार्थः दत्तः। संतापाय प्रभवति इति उदाहरणं। तत्र सांतापिकः संतापयितुं समर्थः इत्यर्थे किं भवति? सांतापिकः इति शब्दः। यः बहु संतापं जनयति, शत्रूणां पीडायै शक्नोति इत्यर्थः। तत्र संतापं जनयति, दुःखं जनयति, कष्टं जनयति यः अधिकं, संतापाय प्रभवति इति सांतापिकः। संग्रामाय प्रभवति इत्यर्थे सांग्रामिकः। एवमेव संताप शब्दात् ठञ् प्रत्ययः इकादेशः सांतापिकः, संग्राम शब्दात् योगाद्यच्च, योगात् यच्च, चकारग्रहणात् ठञ् प्रत्ययः अपि भवति।
चतुर्थ्यन्तात् प्रभवति इत्यर्थः इति शेषः। तस्मै प्रभवति इति सूत्रं ठञ् प्रत्ययः च अनुवर्तते। तर्हि चतुर्थ्यन्तात् योगशब्दात् प्रभवति इत्यर्थे किं किं भवति? यत् प्रत्ययः अपि भवति, ठञ् प्रत्ययः अपि भवति। योगात् यत् च इति पदच्छेदः खलु यत्। तर्हि योगशब्दात् यत् प्रत्ययः अपि भवति, चकारग्रहणेन ठञ् प्रत्ययः अपि भवति। योगाय प्रभवति इति यत् प्रत्यये योग्यः, ठञ् प्रत्यये यौगिकः। योगा प्लस यत् यस्यति चेत् अकारलोपः योग्यः। योगा प्लस ठञ् आदिवृद्धौ यौगा इका यौगिक इति रूपद्वयं। योग्यः इत्यपि रूपमस्ति, यौगिकः इत्यपि रूपमस्ति। कर्मण उकञ् इति अग्रिमं सूत्रं। कर्मण उकञ्, उकञ् प्रत्ययः विद्यते। उकञ् इति प्रत्ययः विद्यते। चतुर्थ्यन्तात् प्रभवति इत्यर्थे उकञ् प्रत्ययः। कर्मणे प्रभवति इति कार्मुकम् इति शब्दः। कर्मण उकञ् चतुर्थ्यन्तात् कर्मशब्दात् प्रभवति इत्यर्थे उकञ् प्रत्ययः स्यात् इत्यर्थः। कार्मुकमिति वस्तुतः रूढी अस्ति। कार्मुकम् इत्युक्ते धनुषः। कथिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वं तत्र दत्तम्। सूत्रार्थः कथं भवति? तत् इति प्राप्तमिति च सामान्ये नपुंसकम् इति तत्र उक्तं। समयः प्राप्तः अस्य इत्यर्थे प्रथमान्तात् समयशब्दात् ठञ् इत्यर्थः। सूत्रार्थः तत्र दत्तः अस्ति। समयः प्राप्तः अस्य इत्यर्थे प्रथमान्तात् समयशब्दात् ठञ् इत्यर्थः। समयः प्राप्तः अस्य इति कृत्वा अर्थे सामयिकम् इति शब्दः। सामयिकम्, सामयिकम्। सामयिकम्, समयः प्राप्तः अस्य इत्यर्थे समयशब्दात् ठञ् प्रत्यये सामयिकम् इति शब्दः। अस्तु, तदभवत्। सामयिकः। अग्रिमं किं सूत्रम् अस्ति? ऋतोरण्। ऋतोरण्, ऋतुशब्दात् अण् प्रत्ययः। ऋतुः प्राप्तः अस्य आर्तम्। ऋतोरण्। ऋतुसम्बन्धितकालः, कालेन। कालः प्राप्तः काल्यं शीतम्।
कालाद्यत् इति कालः प्राप्तः अस्य इत्यर्थे तत्र काल्यं शीतम् एवमेव सरलसूत्राणि सन्ति भो प्रकृष्टे ठञ् कालादित्येव तदस्य इति अस्य प्राप्त इत्यर्थे प्रकृष्टवृत्तेः कालशब्दात् ठञ् इत्यर्थः प्रकृष्टः दीर्घः प्रकृष्टशब्दस्य अर्थः दत्तः दीर्घः इति अत्र प्रकृष्टशब्दस्य अर्थः दीर्घः तर्हि प्रकृष्टः दीर्घः कालः अस्य इति कालिकं वैरम् इंडिया पाकिस्तान कालिकं वैरम् दीर्घः कालः अस्य इति प्रकृष्टः दीर्घः कालः अस्य इति कालिकं कालशब्द महशब्दस्य उत्सवः इत्यर्थः तर्हि इन्द्रमहः इत्युक्ते इन्द्रोत्सवः इत्यर्थः प्रयोजनं नाम फलं कारणं च प्रयोजनशब्दस्य व्याख्या प्रयोजनम् इत्युक्ते फलम् अपि भवितुम् अर्हति प्रयोजनम् इत्युक्ते अत्र कारणम् इत्यर्थेपि प्रयोगः विशाखाषाढात् अण् मन्थदण्डयोः इति अग्रिमं सूत्रम् विशाखाषाढात् अण् मन्थदण्डयोः इति त्रिपदं सूत्रम् विशाखाषाढात् आभ्याम् अण् स्यात् प्रयोजनमित्यर्थे क्रमात् मन्थ दण्डयोः अर्थयोः इति उक्तम् मन्थः इत्यर्थे दण्डः इत्यर्थे विशाखा प्रयोजनम् अस्य वैशाखो मन्थः आषाढो दण्डः इत्यादि वाक्यानि भवन्ति तत्र मथनी भवति खलु मथनी मन्थदण्डः भवति खलु विशाखा शब्दात् आषाढ शब्दात् च प्रथमान्तात् अस्य प्रयोजनम् इत्यर्थे अण् स्यात् समुदायेन मन्थे दण्डे च क्रमात् गम्ये सति इत्यर्थः मन्थे दण्डे च क्रमात् विशाखा शब्दात् मन्थार्थे आषाढ शब्दात् दण्ड आभ्यामिति अधरोत्तरम् आसज्य तयोः रज्जोः मन्थनदण्डम् ऊर्ध्वम् आसज्यते तत्र एकं मन्थनदण्डं स्थापयति पुनः तत्र पुनः अग्रे किमस्ति एकं मन्थनदण्डं तत्र ऊर्ध्वं येन रज्जो तत्र न इति दृश्यते मनोरमायां या गतमस्ति अत्र मम येन रज्ज्वा भ्रामितेन दधि विलोड्यते इति स्थितिः तत्र दधि भवति बहिः तत्र स्थूणामन्ध इति उच्यते मन्थानाख्यदण्डः दण्ड इति उच्यते तस्य कृते यद् दण्डः भवति तद् दण्ड इति उच्यते एवम् आषाढो दण्डः वैशाखो मन्थः इति तथा प्रयोगः अस्ति एतत् सर्वं भिन्नभिन्नस्थानेषु रूढि भिन्नभिन्नस्थानेषु रूढ्या प्रयुज्यते एते शब्दाः तत्र मन्थः इत्युक्ते मथनी इत्यर्थः तत्र यौगिकार्थः नास्ति आषाढः दण्डः पलाशदण्डः इति अस्ति तस्य
आषाढः प्रयोजनम् अस्य इति। शब्दद्वयमपि रूढः, अवयवार्थः अपेक्षितः नास्ति इत्यर्थः। अवयवार्थेन सह तत्र सम्बन्धः न भवति। चूडादिभ्य उपसंख्यानम् इति एकं वार्तिकम्। चूडादिगणः, चूडादिगणपठितशब्देभ्यः तत्र चूडादिगणपठितशब्देभ्यः चूडादिभ्यः प्रथमान्तेभ्यः अस्य प्रयोजनम् इत्यर्थे अण् इत्यर्थः। चूडा, चौडं, श्रद्धा, श्राद्धम् इत्यादि शब्दाः चूडा प्रयोजनम् अस्य। चूडा इति चौलसंस्कारः, चौलसंस्कारः। चूडा इति चूडाकर्म, चूडाकर्म इत्युक्ते चौलकर्म, यदा षोडशसंस्कारेषु भवति। चूडा अण् चौडा इत्यर्थः भवति। डलयोरभेदः, तेन चूडा इति चूला इति चौल इति चौड इति शब्दद्वयमपि भवति तत्र। पितृकार्यादिकं वयं कुर्मः मृतानां कृते, यदा श्राद्धम् इत्युच्यते, श्राद्धं तत्र श्रद्धा इति शब्दः, श्रद्धा प्रयोजनम् अस्य, श्राद्धम् इति शब्दः, श्रद्धा प्रयोजनम् अस्य, श्राद्धस्य प्रयोजनं श्रद्धा प्रयोजनम् अस्य इत्यर्थे श्राद्धम् इति शब्दः। श्रद्धा शब्दात् अण् प्रत्ययः। तावदेव वयम् अत्र तिष्ठामः। अद्य बहु दीर्घम् अभवत्, बहु सूत्राणि जातानि, अद्य 15 सूत्राणि जातानि इति मन्ये।